वसते लक्ष्मी करमध्ये सरस्वती करमुले स्थिता गौरी प्रभाते करदर्शन कुन्मर्पणं ब्रह्माभिः ब्रह्मोग्नो ब्रह्मणाहुता ब्रह्मेव तेन गन्तव्यं ब्रह्मकर्म समाधिना अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणापानसमायुक्ता पचाम्यन्नं चतुर्विधम् सङ्गच्छध्वं सङ्गदध्वं शम्भो मनांसि जनतां देवाभागं यदा पूर्वे सन्ध्यानाना उपासते सन्ध्यानाना उपासते सर्वे भवतु सुखिनः सर्वे सन्तु निरामयं सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः असतो मा सद्गमय तमसो